नमस्कार मित्राणि, शुभसन्ध्या। सीटेट् विंशति एकविंशतिवर्षस्य ये विद्यार्थिनः सन्ति तेषां प्रथमपत्रं तथा च द्वितीयपत्रे एकः विषयः भवति भाषा इति। तत्रापि प्रथमभाषा द्वितीयभाषा अपि द्वयं भवति। तत्र ये प्रथमभाषा अथवा द्वितीयभाषा मध्ये संस्कृतम् इति विषयं स्वीकृतवन्तः तेषां कृते एव अद्यतनसत्रमस्ति। अद्यतनसत्रे वयं चर्चां कुर्मः। भाषाशिक्षणाय यानि यानि चत्वारि कौशलानि सन्ति तेषु प्रथमकौशलविषये यस्य नाम भवति श्रवणकौशलम्। अद्य वयं चर्चां कुर्मः श्रवणकौशलम् इत्युक्ते किं, पुनश्च श्रवणकौशलस्य के माध्यमानि सन्ति, कानि कानि माध्यमानि सन्ति, एतेषु सर्वेषु विषयेषु वयं सम्प्रति चर्चां कुर्मः। तर्हि अद्यतनसत्रं प्रारम्भं कुर्मः। ततः पूर्वं ये मित्रैः साकम् एतद् लिङ्क् शेर् न कृतवन्तः ते अपि कुर्वन्तु, येन सर्वे एतस्य लाभं पातुम् अर्हन्ति। भाषाशिक्षणाय अथवा भाषाशिक्षणाय चत्वारि कौशलानि सन्ति, किन्तु ततः पूर्वं भाषाशिक्षणस्य लक्ष्यं किम् अस्ति तद् किञ्चित् वयं सामान्यरूपेण जानीमः। श्रवणात् प्रयोगं प्रति एव भवति शिक्षणस्य मुख्यलक्ष्यं भवति। अर्थात् प्रारम्भिकसमये वयं शृणुमः तदेव भवति श्रवणं, किन्तु तस्य प्रयोगं यदा वयम् अस्माकं जीवने कुर्मः तदा एव अस्माकं शिक्षणं प्राप्तिः भवति अथवा अस्माकं शिक्षणं पूर्णं भवति। अर्थात् श्रवणात् प्रयोगं प्रति, यथा उदाहरणरूपेण अहम् एकं शब्दं वदामि। बाल्यकाले वयम् 1 2 त्रीणि 4 एते शब्दाः श्रुतवन्तः। यदा लघुबालाः आसन् तदा एते शब्दानां श्रवणम् अस्माकम् अभवत् एव। अनन्तरं संख्यानां प्रयोगः यदा वयम् अस्माकं जीवने कृतवन्तः तदा अस्माकं शिक्षणं सफलतां भवति। अतः शिक्षणम् इत्युक्ते किं? शिक्षणम् इत्युक्ते श्रवणात् प्रयोगं प्रति। यथा बाल्यकाले वयं किं शृणुमः? वर्णानां ज्ञानं भवति, यथा अ आ इ ई एते वर्णानां ज्ञानं भवति। अनन्तरं यदा वाक्ये तेषां प्रयोगं कुर्मः तदा एव तस्य शिक्षणस्य लक्ष्यं पूर्तिं भवति। अस्तु, ज्ञातवन्तः शिक्षणम् इत्युक्ते किम् अथवा शिक्षणम् इत्युक्ते किम्? अग्रिमबिन्दुः अस्ति शिक्षणकौशलं तु वयं जानीमः। मुख्यतः शिक्षणकौशलं द्विविधं भवति। एकं भवति मौखिकम्, अन्यम् एकं भवति लिखितम्। अर्थात् शिक्षणकौशलम् अस्माकं द्विविधं, लिखितं पुनश्च द्वितीयं भवति मौखिकम्। अर्थात् यद् मौखिकं मुखद्वारा यत् कार्यं चलति तद् मौखिकं भवति, किन्तु यद् अथवा यत् कौशलं लिखितरूपेण भवति तद् भवति लिखितकौशलम् इति। तदपि मौखिककौशलं पुनश्च लिखितकौशलम् अपि एतयोः अपि अन्यनामद्वयमपि वयं वक्तुं शक्नुमः। अर्थात् ग्रहणात्मकः पुनश्च अभिव्यक्त्यात्मकः। अर्थात् ग्रहणात्मकः अर्थात् ग्रहणात्मककौशलद्वारा वयं भाषां ग्रहणं कुर्मः, विषयं ग्रहणं कुर्मः। अभिव्यक्ति अर्थात् प्रकाशनं कुर्मः। अर्थात् भाषाग्रहणं येन कौशलेन भवति तदेव कौशलं भवति ग्रहणकौशलम् इति। पुनश्च वयम् अभिव्यक्ति अर्थात् प्रकाशनम्, अस्माकं भावं वयं येन कौशलेन प्रकाशनं कुर्मः तदेव भवति अभिव्यक्त्यात्मककौशलम् इति। किञ्चित् भवन्तः अत्र अधिकं ध्यानं मा प्रेषयन्तु। अत्र कदाचित् अनुस्वारविसर्गस्य कुत्रचित् लोपः अभवत्। एतस्य PDF अहं टेलिग्राम् मध्ये प्रेषयिष्यामि। यदि भवन्तः टेलिग्राम् मध्ये न सन्ति तर्हि टेलिग्राम् समये प्रविशन्तु। अतः भाषा शिक्षणाय अपि इतोपि कौशलद्वयं तु न वदामि, कौशलानां विभाजनं जातम् अत्र। प्रारम्भिकसमये मौखिकाय अपि कौशलद्वयं, लेखनाय कौशलद्वयं, तथैव पुनश्च एतयोः अपि विभाजनं भवति। यथा ग्रहणात्मक अपि कौशलद्वयम्, अभिव्यक्तिनिमित्तम् अपि कौशलद्वयम्। एकवारं पश्यामः किमस्ति। ग्रहणकौशले श्रवणं पठनम् एतद्वयं ग्रहणकौशलस्य अन्तर्भुक्ता भवन्ति। अर्थात् विषयाणां ग्रहणं कदा भवति? श्रुत्वा अस्माकं ज्ञानं भवति। लघुबालाः यदा वयम् आसम्, उदाहरणम् एकं वदामि। लघुबालानां कृते वयं धेनुचित्रं साक्षात् न प्रदर्शयामः, वयं धेनु इति वदामः। अनन्तरं सः धेनु इति शब्दं श्रुत्वा मनसि स्थापयति। तदेव अस्ति ग्रहणम् इति। तेन छात्राणां विषयग्रहणं भवति। शिक्षकः कक्षायां पाठयति, वयं विषयान् स्वमस्तिष्के स्मरणे अपि स्थापयामः, तदपि भवति ग्रहणकौशलं। द्वितीयम् अस्ति पठनकौशलं। स्वयम् अपि वयं पठनं कृत्वा अपि विषयाणां ग्रहणं कुर्मः। अतः ग्रहणकौशलस्य
सोपानद्वयम् अथवा कौशलद्वयं ग्रहणात्मकक्षेत्रे अपि प्रयोगं भवति, तद्भवति श्रवणम्, अन्यमेकं भवति पठनम् इति। अभिव्यक्ति अर्थात विषयाणां प्रकाशनं। वयं स्वभावं कथं प्रकाशनं कुर्मः? कुत्रचित् वयं भाषणं कृत्वा, कुत्रचित् लेखनं कृत्वा। यदि कश्चन पारङ्गतः अस्ति भाषणे, तर्हि सः भाषणम् उक्त्वा एव स्वस्य भावं प्रकाशनं करोति। यथा अस्माकं देशस्य प्रधानमन्त्री महोदयः यदा स्वस्य भावं प्रकटनं कुर्वन्ति तदा सर्वे शृण्वन्ति। अतः अभिव्यक्तिनिमित्तं भाषणम् एकं कौशलं भवति। अन्यथा लेखनद्वारा अपि भवति। भाषणम् इत्युक्ते यथा इलेक्ट्रिक् मीडिया मध्ये, न्यूज़ मध्ये ये संवादः आगच्छति तत्र यः वक्ता अस्ति सः भाषणं ददाति, तदा वयं केवलं टीवीतः दूरदर्शनात् श्रुत्वा वयं संवादं जानीमः। किन्तु न्यूस् पेपर् मध्ये किं भवति? यथा इण्डियन् एक्स्प्रेस् भवतु, द हिन्दू भवतु, दैनिक भास्कर भवतु, यत्र लेखनं भवति वयं तत् सर्वं पठित्वा किं भवति? विषयान् ग्रहणं कुर्मः। किन्तु तत्र ते यः लेखकाः भवन्ति तत्र ते संवादपत्रे स्वस्य भावं तत्र ते प्रकटयन्ति। अतः एवं प्रकारेण अस्माकं कौशलानि अपि इतोपि द्विषु भागेषु विभक्ताः, यथा ग्रहणं पुनश्च अभिव्यक्ति इति। ग्राफ् माध्यमेन एतेषां विषये सामान्यरूपेण अपि वयं चर्चां कुर्मः। भाषाशिक्षणं मुख्यतः द्विधा भवति, अर्थात् किं किं तत्? लिखितम्, अन्यमेकं भवति मौखिकं। लिखितम् एकं विधिः अस्ति अथवा प्रणाली भवति। लिखितद्वारा अपि अस्माकं भाषाशिक्षणं भवति, मौखिकद्वारा अपि अस्माकं भाषाशिक्षणं भवति। भाषा मुख्यतः द्विधा अस्ति, एका अस्ति मौखिकभाषा भवति, अन्येका अस्ति लिखितभाषा। साङ्केतिकभाषाविषये तु भिन्नरूपेण चर्चां कुर्मः। केचन वदन्ति साङ्केतिकभाषा अपि भाषया अन्तर्भुक्ता अस्ति, किन्तु इदानीं छात्राणां पाठनक्षेत्रे साङ्केतिकभाषायाः प्रयोगः न भवति। छात्राणां कृते पाठनकाले सर्वदा लिखितभाषा मौखिकभाषायाः एव सर्वदा प्रयोगः भवति। लिखितभाषा के भवन्ति? लिखितभाषा भवन्ति अस्माकं पठनं पुनश्च लेखनम्, एतद्द्वयं पठनं पुनश्च लेखनम्, एतद्द्वयं लिखितभाषा भवन्ति। किन्तु मौखिकभाषा का अस्ति? मौखिकभाषा भवति श्रवणं पुनश्च भाषणम्, एतद्द्वयं मौखिकं भवति। एतत् चिरस्थायी न भवति। शृणुमः पुनश्च वदामः, एतद्द्वयं मौखिकभाषणस्य मौखिकभाषायाः अन्तर्भुक्तः। किन्तु लेखनं पठनं लिखितभाषायाः अन्तर्भुक्ता भवन्ति। अतः भाषाशिक्षणाय अत्र प्रायतः निश्चिता भवन्ति चत्वारि कौशलानि। एकं प्रारम्भिकसमये श्रवणम्, अनन्तरं द्वितीय भाषणं, पठनं, लेखनम्, एवं प्रकारेण क्रमेषु अपि सन्ति एव। अर्थात् भाषाशिक्षणाय यदि वयं व्यवस्थां कुर्मः छात्राणां कृते, अथवा छात्राणां कृते यदि कल्पनां कुर्मः छात्राणां भाषाशिक्षणाय का पद्धतिः समीचीना भवति, अतः प्रारम्भिकसमये श्रवणं, द्वितीये तेषां कृते अस्माकं भाषणस्य कल्पना भवेत्, तृतीये ते यथा पठिष्यन्ति तदर्थं कल्पना भवेत्, अनन्तरं चतुर्थे लेखनस्य अवसरः भवेत्। अनेन यदि वयं भाषाशिक्षणं कुर्मः तर्हि छात्राणां भाषाशिक्षणे रुचिः भवति, तेषां भाषाज्ञानम् अपि ऊर्ध्वगतिं गच्छति। अर्थात् ऊर्ध्वगतिं प्रति गमनाय सर्वोत्तममार्गः कः? श्रवणं, भाषणं, पठनं, लेखनम्, एवं प्रकारेण सन्ति। अत्र किञ्चित् उदाहरणरूपेण अहं वदामि। यथा वयं बालाः यदा लघु भवन्ति तस्मिन् काले किं भवति? ते गृहे स्वमातृभाषां शृण्वन्ति। मातृभाषायां माता, पिता अथवा या कापि भवति, यत्किमपि भवतु, मातुः पितुः सम्भाषणमपि ते मातृभाषायां शृण्वन्ति। अनन्तरं ते भाषणं कुर्वन्ति। अतः ते प्रारम्भिकसमये मातृभाषां शृण्वन्ति, अतः अनन्तरं ते तया भाषया एव स्वस्य भावं प्रकटनं कुर्वन्ति। अनन्तरं पुस्तकं पठन्ति, अन्ते गत्वा ते लिखन्ति। अन्ते गत्वा ते किं कुर्वन्ति? लिखन्ति। अतः सर्वे बालाः, भवन्तः भारते पश्यन्तु, भारते इति न विश्वस्तरे अपि पश्यन्तु, सर्वे जनाः मातृभाषया दक्षाः भवन्ति। किमर्थं? ते वक्तुं समर्थाः भवन्ति, लिखितुं समर्थाः भवन्ति। ते मातृभाषया किमपि विषयचर्चा भवति चेत् तद् अवगन्तुम् अपि शक्नुवन्ति। तस्य कारणं किं? न ते ऊर्ध्वगतिं प्राप्नुवन्ति। किमर्थं प्राप्नुवन्ति? न प्रारम्भिकसमये तेषां श्रवणकौशलस्य वृद्धिः भवति, द्वितीय भाषणकौशलस्य, तृतीय पठनकौशलस्य, अन्ते चतुर्थकौशलं लेखनकौशलस्य वृद्धिः भवति। किन्तु भवन्तः द्रष्टुम् अर्हन्ति, इदानीं भारते प्रायः 100 वर्षाणि जातानि, तथापि भारते जनाः
आङ्ग्लभाषां वक्तुं समर्थाः न भवन्ति। किन्तु आङ्ग्लभाषा तु प्रायः आङ्ग्लजनानां समये एव भारते प्रचलिता अभवत् एव, तथापि छात्राः किमर्थम् आङ्ग्लभाषां वक्तुं न समर्थाः भवन्ति? आङ्ग्लभाषा इति न, अन्यभाषामपि भवन्तः पश्यन्तु, यथा मातृभाषां विहाय अन्य यां कामपि भाषां पश्यन्तु, तया भाषया छात्राः तथा समर्थाः न भवन्ति यथा मातृभाषया भवन्ति। किमर्थं नाम तस्य कारणं भवति, भवन्तः आङ्ग्लभाषां पश्यन्तु, प्रारम्भिकसमये गृहे जनाः आङ्ग्लभाषया वार्तालापं न कुर्वन्ति, यस्मात् कारणात् छात्राः किं कुर्वन्ति, विद्यालयं प्रति गच्छन्ति अथवा ट्यूशन् प्रति गच्छन्ति, तत्र शिक्षकः प्रारम्भिकसमये नाम पाठयति, लेखनस्य कार्यम् आरम्भं करोति, यथा ए बी सी एतेषाम् अक्षराणां प्रारम्भिकसमये लेखनकौशलस्य वृद्धिं करोति, अनन्तरं तेषां पठनाय सः व्यवस्थां करोति, अनन्तरं सः कुत्रचित् वदति अथवा न वदति तदपि न पश्यति, अन्ते श्रवणम् एव भवति। अतः तस्यां भाषायाम् ऊर्ध्वगति प्राप्तं न भवति, सः कदापि तया भाषया सक्षमताम् अपि प्राप्तुं न अर्हति। अतः भाषाशिक्षणाय ऊर्ध्वगतिं कदा प्राप्तिं भवति, यदा वयं श्रवणं, भाषणं, पठनं, लेखनकौशलस्य विकासं कुर्मः, तदा सम्भवति। किन्तु यदि वयं लेखनं, पठनं, भाषणम् एवं रूपेण कुर्मः, कदापि अस्माकं भाषाज्ञानं वृद्धिः भवितुं न अर्हति। अतः सर्वदा अस्माकं ध्यानं भवेत्, यदि छात्राणां यदि वयं भाषाज्ञानं वृद्धिं कर्तुम् इच्छामः, तर्हि सर्वदा श्रवणं, भाषणं, पठनं, लेखनकौशलस्य एव छात्राणाम् अनेन क्रमेण विकासं कुर्मः एव। अत्र पश्यन्तु भवन्तः, ध्वनियुक्तभाषा का भवति, श्रवणं, द्वितीयमस्ति श्रवणं, भाषणम्, एतद्वयं ध्वनियुक्तं भवति। किन्तु लिपियुक्तं के भवन्ति, लिपियुक्तं भवति पठनं, लेखनं। वयं पश्यन्तु, वयं यत् किमपि लिखामः तत् लिपियुक्तं पश्यन्तु, अत्र अहं यद् पठामि अथवा यद् वदामि तद् भवति भाषणं, भवन्तः तत् शृण्वन्ति, अतः तत् सर्वं ध्वनियुक्तम् अस्ति। किन्तु अत्र स्क्रीन् मध्ये भवन्तः यत् किमपि पश्यन्ति, अर्थात् यत् दृष्ट्वा अपि भवन्तः अग्रे अपि स्मरणे स्थापयिष्यन्ति, तत्सर्वं भवति पठनं। पुस्तकं दृष्ट्वा वयं पठामः, तत्सर्वं लिपियुक्तं भवति। अहमत्र भवन्तः एतत् दृष्ट्वा अपि नोट्बुक् मध्ये अपि स्थापयन्ति, तदपि अस्ति लिपियुक्तम्। एतत्तु किञ्चित् स्पष्टताम् अभवत्। अग्रे किञ्चित् पुनः पश्यामः। ग्रहणम्, अभिव्यक्ति। ग्रहणम् अर्थात् विषयग्रहणम्, अर्थात् भावग्रहणं। किमपि यथा द्रव्यं वयं ग्रहणं कुर्मः, तथैव भाषां ग्रहणाय अपि कौशलद्वयं। किं किम् इत्युक्ते श्रवणं भवति एकं, पुनश्च अस्ति पठनं। वयं श्रुत्वा अपि विषयस्य ज्ञानम् अपि अस्माकं भवति। यथा भवन्तः अहं यद् वदामि तत् शृण्वन्ति, केचन स्क्रीन्शाट् स्वीकुर्वन्ति, केचन नोट्बुक् मध्ये स्थापयन्ति, किन्तु केचन केवलं शृण्वन्ति। श्रुत्वा अपि तेषां तेषां वर्धनं भवति। अतः श्रवणकौशलं किं भवति, कश्चन अत्यन्तमहत्त्वपूर्णं भवति विषयग्रहणाय। तथैव अन्यमेकमस्ति पठनं। केचन पुस्तकं पठित्वा अपि ज्ञानग्रहणं कुर्वन्ति। इतोपि एकम् उदाहरणम् अत्र वदामि। केचन छात्राः यथा माहेश्वरसूत्राणि श्रुत्वा केचन स्वस्य स्मरणे स्थापितवन्तः, केचन तद् केवलं पठित्वा अपि स्मरणे स्थापितवन्तः। अर्थात् विषयग्रहणाय सोपानद्वयम्, एकमस्ति श्रवणम्, अन्यमेकं भवति पठनं। तथैव अभिव्यक्ति अर्थात् भावप्रकटनम् इति भवन्तः अवगच्छन्तु। भावप्रकटनाय भाषणम् एकं कौशलमस्ति, अन्यमेकमस्ति लेखनं। भाषणकौशले किं भवति, अथ अहम् इदानीं मम भावम् अत्र प्रकटयामि, एतद् भाषणं भवति। अत्र अहं स्क्रीन् मध्ये यत् भवन्तः पश्यन्ति तद् अहं पूर्वं लिखितवान्, अतः एतद् भवति लेखनमेव। अतः भावप्रकटनाय अपि कौशलद्वयं, भाषणं, लेखनम्। अतः एतत् सर्वं स्मरणे स्थापयन्तु, प्रश्नः भवितुम् अर्हति एव। यथा विषयग्रहणाय श्रवणपठनकौशलमस्ति, तथैव भावप्रकटनाय किं कौशलं सन्ति। अतः एतत् सर्वं किञ्चित् स्मरणे स्थापनीयम् अस्माकम्। अद्यतनसत्रं वयं मुख्यं बिन्दुं प्रति आगच्छामः, श्रवणकौशलविषये। अद्यतन अस्माकं तु मुख्यमासीत् श्रवणकौशलमेव, किन्तु वयम् एतत् परित्यज्य केवलं शिक्षणकौशलानां विषये सामान्य चर्चा जाता। इदानीं श्रवणकौशलविषये पश्यामः। श्रवणकौशलम् अर्थात् कर्णाभ्यां ध्वनिग्रहणं श्रवणम् इति उच्यते। अर्थात् अस्माकं कर्णद्वारा, कर्णद्वयमस्ति, अतः कर्णाभ्याम् इति लिखितमस्ति। कर्णद्वारा ध्वनिग्रहणं, यत् किमपि वयं शृणुमः तदेव श्रवणम् इति उच्यते। श्रवणम् इत्युक्ते किम्, अर्थात् यत् किमपि वयं शृणुमः, यदि
यानं गच्छति तस्य शब्दं भवति, तत् शब्दं श्रुत्वा वयं जानीमः यत् एतद् रेल् यानम् अस्ति। वयं वने भ्रमामः, तत्र कुत्रचित् बहु दीर्घ उच्चस्वरं वयं शृणुमः, मधुरस्वरं शृणुमः, मधुरस्वरं श्रुत्वा वयं जानीमः एतत् कोकिलस्य स्वरः अस्ति। कर्कशस्वरं श्रुत्वा वयं जानीमः एतद् काकस्य स्वरः अस्ति। अतः श्रवणकौशलम् इत्युक्ते किं नाम कर्णाभ्याम् अस्माकं यत्किमपि ध्वनिं वयं शृणुमः तदेव श्रवणम् इति उच्यते। श्रवणकौशलं वयं भाषाशिक्षणस्य प्रारम्भिककौशलं भवति, प्राथमिककौशलं भवति। पूर्वमेव अहम् एतस्मिन् विषये स्पष्टतां कृतवान्। प्रथमकौशलमेव भवति भाषाशिक्षणस्य। यदि अन्ते तद्यदि स्थापयामः तर्हि कदापि छात्रः भाषाशिक्षां प्राप्तुं नार्हति। तत्र श्रवणकौशलम् अपि द्विविधं भवति। एकं भवति सामान्यम्, अन्यम् सामान्यश्रवणं, द्वितीयं भवति चयनात्मकश्रवणम् इति। एतस्मिन् विषये अपि स्पष्टतां करोमि। अस्माकं वयं यत्किमपि शृणुमः तदपि किं भवति द्विषु भागेषु विभक्तः भवति। एकं भवति सामान्यश्रवणम्, अन्यम् एकमस्ति चयनात्मकश्रवणं। सामान्यश्रवणस्य के आयामः सन्ति, के सोपानानि सन्ति तदपि पश्यामः। प्रारम्भिकसमये जानातु सामान्यश्रवणम् इत्युक्ते किं? सामान्यश्रवणम् इत्युक्ते विषयागतश्रवणं। यः विषयः विषययुक्तः अस्ति, अर्थात् शिक्षकः कक्षायां यत्किमपि पाठयति, अर्थात् गद्यांशः अस्ति, शिक्षकः गद्यांशं कक्षायां पठति, तद् गद्यांशं यदा वयं आनन्देन यदा शृणुमः, सानन्दं यदा शृणुमः, तदा एव किं भवति सामान्यश्रवणं भवति। शिक्षकः कक्षायां कवितां श्रावयति, वयं सर्वे आनन्देन शृणुमः, तदेव सामान्यश्रवणस्य उदाहरणं भवति। तथैव सामान्यश्रवणम् अपि किं भवति पञ्चेषु भागेषु विभक्तः भवति। एकं प्रारम्भिकसमये भवति पर्याप्तश्रवणं, शान्तचित्तश्रवणम्, एकाग्रश्रवणम्, अनौपचारिकश्रवणं, बाधाहीनश्रवणम्। एवं प्रकारेण अस्माकं सामान्यश्रवणमपि पञ्चभागेषु अपि विभक्तः अस्ति। पर्याप्तश्रवणम् इत्युक्ते यः विषयः अस्माकं पाठ्यपुस्तक अन्तर्गतः भवति, पाठ्यपुस्तक अर्थात् अस्माकं विषय अन्तर्गतः भवति, तदेव भवति पर्याप्तश्रवणम्। अर्थात् तद् विषयं वयम् अधिकाधिकं शृणुमः, तद् पुस्तकमपि वयं वारम्वारमपि पठित्वा श्रोतुम् इच्छामः, अतः तदेव भवति पर्याप्तश्रवणस्य अन्तर्भुक्तः भवति। विषयगतः अस्ति, मुख्यविषयः अस्ति, रुचिः आगच्छति, तदा यद् वयं शृणुमः तदेव भवति पर्याप्तश्रवणम्। अग्रे अस्ति शान्तचित्तश्रवणं। यद् विषयं वयं शान्तेन सह शृणुमः तदेव भवति शान्तचित्तश्रवणं। यथा वने भवतु अथवा प्रान्तरे भवतु, यत्र शान्तरूपेण शृणुमः तदेव शान्तचित्तश्रवणम्। एकाग्रश्रवणम्, एकचित्तेन यदा शृणुमः, अर्थात् शिक्षकः यत्किमपि पाठयति अस्माकं ध्यानम् अन्यत्र नास्ति, केवलं शिक्षकस्य भाषणे एव अस्ति, अतः तदेव भवति एकाग्रश्रवणम्। अनौपचारिकश्रवणम्, अनौपचारिकं श्रवणम् अर्थात् विषयबहिर्भूतः अस्ति, शिक्षकः एकम् उदाहरणं वदति, तद् यदा वयं शृणुमः तदेव भवति अनौपचारिकश्रवणं। बाधाहीनश्रवणं, बाधाहीन अर्थात् यत्र ध्वनिः नास्ति, तथैव तादृशी स्थाने उपविश्य श्रवणमेव बाधाहीनश्रवणं भवति। एवं प्रकारेण सामान्यश्रवणस्य पञ्चसोपानानि सन्ति। तथैव अग्रे अस्ति चयनात्मकश्रवणं। चयनात्मकश्रवणम् इत्युक्ते किं? विषयबहिर्भूत अर्थात् पाठ्यबहिर्भूत अर्थात् शिक्षकः कदाचित् कक्षायां पाठयति, कक्षायां पाठनकाले सः किं करोति? उदाहरणानि संस्थापयति। उदाहरणानि तु विषययुक्तः न भवति, उदाहरणानि विषयबहिर्भूतः भवति एव। अर्थात् शिक्षकः किं करोति? काकस्य कथां श्रावयति, काकस्य कथा श्रावणकाले अथवा पञ्चतन्त्रस्य एकं कथां श्रावयति। कथां श्रवणकाले सः किं करोति? अन्यम् उदाहरणं तत्र स्थापयति। सः तद् उदाहरणं विषययुक्तं न भवति, तद् उदाहरणं विषयबहिर्भूतः भवति, तथापि छात्रः तद् आनन्देन शृणोति। वयमपि अस्माकं जीवने यथा शिक्षकः कदा कदा पाठयति चेत् उदाहरणानि ददाति, उदाहरणानि वयं किं कुर्मः? एव आनन्देन शृणुमः, तदेव भवति चयनात्मकश्रवणः। एतदपि किं भवति? पञ्चसु भागेषु विभक्तः। यथा समस्यामूलकं, नूतनशब्दग्रहणं, संरचनात्मकपदः, व्याकरणरूपः, सन्दर्भवाक्य। प्रायः एते विषयाः अत्यधिकमहत्त्वपूर्णाः न भवन्ति, अतः एतस्मिन् विषये अधिकं स्पष्टतामपि न करोमि। अतः सामान्यरूपेण ज्ञातवन्तः श्रवणकौशलविषये। इदानीं श्रवणकौशलस्य वृद्धिनिमित्तं के आयामाः सन्ति जानीमः, पुनश्च श्रवणकौशलस्य लक्ष्यं किम् अस्ति तदपि जानीमः सामान्यरूपेण। श्रवणकौशलस्य विकासाय कानिचन साधनानि सन्ति, यथा गुरुमुखात्
यदा बालः भवति तदा सः किं करोति, स्वस्य श्रवणकौशलविकासं कथं करोति नाम शिक्षकस्य मुखात् भवतु अथवा गुरुमुखात् भवतु, श्रुत्वा श्रुत्वा अपि स्वस्य श्रवणकौशलस्य वृद्धिः करोति। यथा प्राचीनकाले तु पुस्तकं तथा तु न आसीत्। शिक्षकः तस्मिन् काले किम् आसीत्, तु परम्परागतपद्धतिः आसीत्। तदा शिक्षकः एकं वेदस्य एकम् अंशम् एव सः तत्र गानं कुर्वन् आसीत्। तदा छात्रः तदेव भागं तथैव श्रुत्वा एव स्वस्य स्मरणे स्थापयन् आसीत्। प्राचीनकाले तु पुस्तकपरम्परा न आसीत् एव, तत्र रटनप्रक्रिया एव आसीत्, कण्ठस्थप्रक्रिया आसीत्। अतः तस्मिन् काले छात्रः किं करोति, गुरुमुखात् केवलं श्रुत्वा श्रुत्वा एव स्वस्य ज्ञानवृद्धिं कुर्वन् आसीत्। द्वितीयः भवति किं, परिवारसदस्यः। द्वितीयः इति न वदामि, एतद् अन्यमेकम् अस्ति परिवारसदस्यः। वयं स्वयमपि पश्यामः, ये छात्राः अथवा ये विद्यार्थिनः, ये बालाः गृहे पितुः मातुः साकम् अधिकं वार्तां कुर्वन्ति, तेषां श्रवणकौशलं बहु सम्यक् भवति। किन्तु ये दूरवाण्याम् अधिकव्यस्ताः भवन्ति, तेषां श्रवणकौशलं तथा न भवति। अतः परिवारसदस्याः अपि श्रवणकौशलस्य एकः अंशः भवन्ति। यथा बालाः बाल्यकाले वदन्ति माता पिता एतत् सर्वं ज्ञानं ते कुतः प्राप्नुवन्ति, दूरवाणीतः यूट्यूब्तः तु न प्राप्नुवन्ति। ते कुतः प्राप्नुवन्ति, गृहात् एव प्राप्नुवन्ति। गृहस्य जनः, परिवारसदस्यः एव एतत् सर्वं विषयं पाठयन्ति। माता पिता भ्राता भगिनी एतत् सर्वं ते पाठयन्ति। अग्रे इतोपि किमस्ति, आकाशवाणी दूरवाणी ध्वनिमुद्रणयन्त्रम्। एतेषु यन्त्रेषु अपि ज्ञानवर्धनम् अस्माकं भवति। एतेषु यन्त्राणां द्वारा अपि वयम् अस्माकं श्रवणकौशलस्य विकासमपि कुर्मः एव। आकाशवाणीतः अपि वयं गीतानि शृणुमः, तस्मात् अपि वयं संवादः शृणुमः। केचन तत्सर्वं श्रुत्वा श्रुत्वा अपि भाषणस्य अभ्यासं कुर्वन्ति। दूरवाणीतः अपि तथैव भवति। ध्वनिमुद्रणार्थं CD केसेट् इति वदामः, CD तेन अपि ज्ञानवर्धनं भवति। ध्वनिविस्तारकयन्त्रम्, एते सर्वे एव केचन अस्माकम् उपायनानि सन्ति। एतैः अस्माकं किं भवति, श्रवणकौशलस्य वृद्धिः भवति। अग्रे अस्ति एतस्य श्रवणकौशलस्य वृद्धिः इत्यस्य अस्माकं लक्ष्यं किमस्ति नाम ह्रस्वदीर्घप्लुतवर्णानाम् उच्चारणज्ञानम्। अर्थात् वयं तु वर्णः इति वदामः, स्वरवर्णः व्यञ्जनवर्णः इति वदामः, किन्तु तेषाम् उच्चारणस्थानमपि भिन्नं भिन्नम् अस्ति। यथा अ इति कथनकाले ह्रस्व भवति, किन्तु आ इति वर्णस्य उच्चारणकाले दीर्घः भवति। अतः उभयोः वर्णयोः मध्ये यथा प्रभेदः अस्ति, तद् ज्ञानम् अपि छात्राणां भवेत्। तदपि एकम् अस्माकं लक्ष्यं भवेत्। द्वितीयमस्ति दीर्घवर्णं, ह्रस्ववर्णं तु ज्ञातवान्, दीर्घवर्णमपि ज्ञातवान्। प्लुतवर्णानां प्रयोगः, ह्रस्व दीर्घ प्लुत एतेषां वर्णानाम् उच्चारणम् अपि यथा सम्यक् रूपेण छात्राः करिष्यन्ति, तदर्थं तदपि अस्माकं लक्ष्यं भवेत्। पुनश्च अल्पप्राणमहाप्राणवर्णयोः प्रभेदः। अल्पप्राणः महाप्राणवर्णयोः प्रभेदः यथा क ख ग घ। एवं प्रकारेण ये अल्पप्राणवर्णाः सन्ति, ये महाप्राणवर्णाः सन्ति, तेषां विषये अपि छात्राणां यथा ज्ञानं भविष्यति। उभयोः वर्णयोः मध्ये कः प्रभेदः अस्ति तत् सर्वं तथा ये ज्ञास्यन्ति, तत् यथा ते ज्ञास्यन्ति तदर्थम् अपि अस्माकं प्रयासः भवेत्, अस्माकं लक्ष्यं भवेत्। अर्थात् अल्पप्राणः महाप्राणवर्णयोः प्रभेदः। एकम् उदाहरणं वदामि। एकः बालः DAV मध्ये पठन् आसीत्, नवमी कक्षायाम् इदानीं पठति, किन्तु सः इदानीमपि ख पुनश्च ग वर्णयोः मध्ये प्रभेदः न जानाति। ट ठ वर्णयोः मध्ये प्रभेदः न जानाति। वर्णानाम् उच्चारणे श्रवणशक्तिः यदि न्यूनं भवति, पुनश्च सम्यक् रूपेण यदि छात्रः वर्णस्य ग्रहणं न करोति, तर्हि अनेन किं भवति, छात्रस्य किं भवति, लेखनकौशले एव समस्या भवति। तत्र शिक्षकः उपविश्य भिन्नं किमपि वदति, ट इति वदति, छात्रः ठ इति लिखति। अतः एतेषां वर्णानां प्रयोगविषये अपि अस्माकं ध्यानं भवेत्। यथा अत्र उदाहरणरूपेण अहं वर्णत्रयं लिखितवान्, स स स। प्रायः उत्कले उभयोः नाम वर्णत्रयस्य एव उच्चारणं समानरूपेण भवति। श किन्तु श श श एवं प्रकारेण शत्रयस्य भिन्नं भिन्नम् उच्चारणम् अस्ति। किन्तु एते यथा एते वर्णानां विषयम् उक्तवान्, तथैव व ब व वर्णयोः उच्चारणे प्रभेद इत्यादि विषये अपि छात्राणां पाठनं भवेत्। एतत् सर्वम् अस्माकं लक्ष्यं भवेत्। महर्षि जैमिनिमपि मीमांसामध्ये अपि उक्तवान्, स्तोत्रग्रहणे हि लोके शब्दप्रसिद्धः। अर्थात् विषयं ग्रहणाय
यः सम्यक् रूपेण अपि विषयं ग्रहीतुम् इच्छति, यदि तस्य श्रवणशक्तिः सम्यक् भवति तर्हि सः अवश्यं तस्य भावमपि सम्यक् रूपेण अपि अग्रे अपि तस्य परिप्रकाशनं करिष्यति। इदानीं बाल्यस्तरे, प्राथमिकस्तरे, माध्यमिकस्तरे, पुनश्च उच्चस्तरे अस्माकं किं किं लक्ष्यं भवेत्, अर्थात् किं किं वयम् उपस्थापयामः येन छात्राः छात्राणां श्रवणकौशलस्य विकासं भवितुम् अर्हति। यदि वयं प्राथमिकस्तरे गत्वा यदि केवलं लेक्चर्वत् एव यदि भाषणं दद्मः, तेन छात्राणां भाषाशिक्षणरुचिः न भविष्यति। यथा अहम् इदानीम् अनर्गलरूपेण संस्कृतेन वदामि, तथैव यदि गत्वा अहं यदि प्रथमे अथवा द्वितीयश्रेणी छात्राणां कृते संस्कृतं पाठयामि, ते छात्राः तु तदा संस्कृतं पठितुं कदापि न इच्छन्ति। अतः तेषां कृते किं भवेत् नाम प्राथमिकस्तरे छात्राणां कृते शिशुगीतानि भवेत्, अभिनयगीतानि भवेत्, हास्यवीरकथा च श्रावणीया तेषां कृते। शिशुगीतानि निमित्तं भवन्तः संस्कृतभारत्याः पुस्तकानि सन्ति, तेषाम् अवलोकनं कर्तुम् अर्हन्ति। अभिनयगीतानि यथा शिशुगीतानि मम माता देवता शिशुगीतं भवति, एकः शृगालः अभिनयगीतं भवति। एतत् सर्वं यदि शिक्षकः अभिनयं कृत्वा यदि चालयति, शिशुगीतानि भवतु, अभिनयगीतानि यदि सः तथैव चालयति कक्षायां, तर्हि छात्राः अपि सानन्दम् अपि विषयं शृण्वन्ति, भाषाम् अपि ते अवगन्तुम् अर्हन्ति। बालाः भवन्ति, लघुबालाः, तेषां कृते अपि हास्यवीरकथा कथाः अपि यदि वयं श्रावयामः, तेन इतोपि तेषां पठने रुचिः आगच्छति। अग्रे अस्ति पुनः माध्यमिकस्तरे अस्माकं किं लक्ष्यं भवेत्, शिक्षकः करुणवीरहास्य हास्यपेतकथा श्रावयितुं शक्नोति। तथा माध्यमिकस्तरे किञ्चित् उच्चतरम् अस्ति, अतः तत्र शिक्षकः करुणवीरकथा भवतु, महापुरुषाणां कथा भवतु, एतः कथा यदि तत्र श्रावयति तर्हि छात्राणामपि नाम किं भाषां पठितुमपि, भाषां शिक्षां ग्रहीतुमपि इच्छा भवति। उद्देश्येन अस्माकं किम् अस्ति, छात्राः यथा, अर्थात् श्रवणकौशलस्य उद्देश्यं किम् अस्ति, छात्राः यथा सरलं शुद्धं च संस्कृतं वक्तुं समर्थाः भवेयुः, पुनश्च सरले शुद्धे च संस्कृते स्वीयान् विचारान् लिखितुं प्रभवेयुः। एतद् अस्माकं लक्ष्यमस्ति। यदि छात्रः सम्यक् रूपेण शब्दस्य ग्रहणं करोति, यदि सम्यक् रूपेण एकमेकं शब्दं वर्णं यदि जानाति, तर्हि अग्रे किं करोति, स्वस्य भावम् अपि सम्यक् रूपेण प्रकटयितुम् अर्हति। यदि सः मूर्धन्यस, तालव्यस, दन्त्यस मध्ये यदि प्रभेदं न जानाति, तर्हि तथैव सः अपि अग्रे लिखति। यथा शौर्यदीपः इति एकः वर्णः अस्ति, शब्दः अस्ति। भवन्तः एतदपि कामेण्ट् बाक्स् मध्ये अपि लिखन्तु, भवन्तः कथं लिखन्ति एतस्य वर्णस्य शौर्यदीपः इति शब्दं भवन्तः कथं लिखन्ति, तदपि वयम् एकवारं पश्यामः। अस्माकं उच्चारणं कियत् शुद्धताम् अस्ति तदपि वयं ज्ञातुं पारयामः। अतः श्रवणकौशलस्य मुख्यम् उद्देश्यं किमस्ति नाम, तत्र छात्राः स्वभावं कथं सम्यक् रूपेण प्रकटयिष्यन्ति, तदेव अस्माकं मूलं लक्ष्यं भवति। इतोपि किञ्चित् सामान्यविषयाः केचन सन्ति। छात्राणां मानसिकविकासः भवति, पुनश्च छात्राः नूतनशब्दान् अपि जानन्ति, तेषां शब्दकोशस्य अपि बुद्धिः अपि भवति। ये छात्राः भवन्ति तेषां मानसिकविकासः भवति, ते नूतनशब्दान् अपि जानन्ति श्रवणकौशलस्य विकासद्वारा। शिक्षां प्रति तेषाम् आग्रहः वर्धते, तेषाम् उच्चारणे शुद्धता आगच्छति। ये छात्राः भवन्ति, यदा ते सम्यक् रूपेण शृण्वन्ति, तदा तेषां किं भवति, शिक्षां प्रति तेषाम् आग्रहवर्धनं भवति। द्वितीये, ते उच्चारणे अपि शुद्धता आगच्छति। अग्रे किं कुर्वन्ति ते, वादविवादौ तथा च कुत्रचित् विवादः अर्थात् डिबेट् द्वारा, काम्पिटिशन् द्वारा स्वस्य भावान्, तर्कान् अपि समुचितशैल्या प्रकटयितुं समर्थाः भवन्ति। अतः एतदस्माकं केचन सामान्यलक्ष्यानि भवन्ति, किन्तु अस्माकं मूलं लक्ष्यं किमस्ति, छात्राः कथं स्वस्य भावं सरलं शुद्धरूपेण यत्र कुत्रापि स्वस्य विचारान् प्रकटयितुं समर्थाः भविष्यन्ति, तदेव अस्माकम् एकं मुख्यं लक्ष्यम् अस्ति एव। एतदेव अद्यतनसत्रमासीत्, यत्र वयं केवलं चर्चां कृतवन्तः श्रवणकौशलविषये। भवन्तः अपि सम्यक् रूपेण ज्ञातवन्तः एतस्मिन् विषये इति चिन्तयामि। यदि सत्रं सम्यक् आसीत् तर्हि एतद् लिङ्क् भवन्तः स्वस्य मित्रैः साकमपि शेर् कर्तुमपि अर्हन्ति। विरमामि मित्राणि, पुनः मिलामः अग्रिमसत्रे। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।